श्रीलक्ष्मी रमणं नवमी गौरी रमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। नामार्थनिर्णयः एकं प्रातिपदिकार्थः इति पक्षः निरूपितः। तत्र एकमिति यद्यपि उक्तं तथापि जातिः व्यक्तिः इति उभयोः जातिः व्यक्तिः इति उभयोः नामार्थत्वेन स्वीकारः आवश्यकः इति जातम् इतः पूर्वम् उक्तं। तदेतदभिप्रेत्य आहा एतत् सर्वं मनसि निधाय वदति द्विकम् इति इत्युक्ते एकमिति पक्षे जातिः एव अर्थः इति स्वीकारे व्यक्तिविषये श्रमः अनुभूयते। व्यक्तिः एव नामार्थः इति स्वीकारे तावत् जातित्यागेन कश्चन क्लेशः भवति। एवञ्च अनन्तरं किम् उक्तं जातिविशिष्टव्यक्तौ शक्तिः इति तथा उक्तं। शक्तिः तावत् இதெல்லாம் ஏமாத்தல் வேலை இதெல்லாம். அதாவது शक्तिः तावत् शब्दस्य व्यक्तौ एव विद्यते, परन्तु सा केवला व्यक्तिः न अपितु जातिविशिष्टा व्यक्तिः। एवं व्यवहारः परन्तु एवं व्यवहारः सर्वथा हास्ययोग्यः इति न। स्वयमपि वदामः अहं दास्यामि, परन्तु यः स्त्रीविशिष्टः तस्मै एव किं पूजकत्वं दास्यामि। अर्चकत्वं कस्य इत्युक्ते स्त्रीविशिष्टस्य पत्नीविशिष्टस्य एव अर्चकत्वं। तत्र पश्यतु, अर्चकत्वसेवा कैङ्कर्य अवकाशः तावत् पुरुषाय एव दीयते, परन्तु सः पुरुषः स्त्रीविशिष्टः स्यात्। एवञ्च स्त्रीरहितस्य अवकाशः नास्ति, केवलस्त्रियाः अपि अवकाशः नास्ति। स्त्रीविशिष्टस्य पुरुषस्य इति यथा व्यवहारः तद्वत् जातिविशिष्टव्यक्तौ शक्तिः அப்படின்னு ஏகம்னு சொன்னதுனால कः व्यवहारे कीदृशभेदः अनुभूयते इत्युक्ते पत्नीविशिष्टस्य एव पुरुषस्य कैङ्कर्यादि अवकाशदानेन तम् उद्दिश्य एव तादृश अवकाशः कल्प्यते। एवञ्च तादृश अवकाशेन यः लाभः भवति, अवकाशस्वीकारेण सेवास्वीकारेण यः लाभः भवति, सः लाभः तस्मै एव गच्छति, परन्तु सः स्वयं न भुङ्क्ते, पत्न्या सह भुङ्क्ते। अकौण्टबिलिटि तावत् एकस्य एव, फलभोक्तृत्वं तावत् उभयोः। आदि मादिरि जातिविशिष्टव्यक्तौ शक्तिः इत्युक्ते शब्दस्य व्यक्त्या सहैव सम्बन्धः, परन्तु व्यक्तिं बोधयति शब्दः, परन्तु सः व्यक्तः जातिविशिष्टः विद्यते। அது மாதிரி நம்ம லோக விவகாரம் மாதிரி இதை வச்சுக்கணும். இப்படி வச்சுட்டா இது தப்பு இல்லைன்னு தோணும். இல்லைன்னா என்ன ஆகிடும், இது என்னடா இது சும்மா ஏமாத்துற மாதிரி இருக்கேன்னு தோணும். நம்ம லோகத்தில் இந்த விவகாரம் இருக்கே இருக்கா, நிறையவே இருக்குது. நான் சும்மா ஆலயம் சொன்னி இந்த மாதிரி நிறைய விவகாரம் இருக்குது. एवञ्च भवतु तदे अप एवञ्च जाति त्यागे जातिं त्यक्तुं न शक्नुमः किल, तर्हि जातौ पृथक् शक्तिः भवतु அப்படின்னு ரெண்டாவது तदेतद्विकम्र पक्षं जातिव्यक्ति इत्यर्थः। जातिव्यक्ति प्रातिपदिकार्थौ इत्युक्ते अस्मिन् पक्षे एकस्य एव शब्दस्य उभयत्र शक्तिः विद्यते। उभयत्र पर्यायशब्दमिल्ल, ஞாபகம் வச்சுக்கோங்க. सैन्धवशब्दस्य लवणे अपि शक्तिः विद्यते, अश्वेपि शक्तिः विद्यते इत्युक्ते पर्यायशब्दः। कदाचित् लवणरूपम् अर्थं त्यक्तुं पारयामः, कदाचित् अश्वरूपम् अर्थं त्यक्तुं पारयामः। अत्र न, अत्र कथम् इत्युक्ते उभयोः रटमाट् वण्डि मारि अदेल्ल नाम लौकिकदृष्टान्तः अस्माकम् अपेक्ष्यते। तदानीमेव प्रकृतविषयः दृढः भवति सम्यक्। अथवा अयं तावत् लोक असम्बद्धः कश्चन व्यवहारः, लोक असम्बद्धत्वेन केचन अंशाः सिद्धान्ताः एतैः अङ्गीक्रियन्तेன்ற மாதிரி வந்துரும். அப்படி இல்லை, இது நம்ம லோகத்துலையும் एतत् सदृशः व्यवहारः अस्ति इति ज्ञाते प्रकृते तावत् अत्यन्तं विश्वासः स्यात्, श्रद्धातिशयः स्यात्। अत एव सर्वेपि शास्त्रकाराः दृष्टान्तवक्तारः तेषां அவாளுக்குன்னு ஒரு திருஷ்டாந்தம் ஆப்பிடுமே, அது எப்படி தான் ஆப்பிடுறதோ தெரியல. तेषां मतानां पोषणार्थं तेषां कश्चन विलक्षणः दृष्टान्तः प्रतीयते एव भवतु।
अत्र तावत् शब्दे उच्चार्यते यथा वा गोद्वयविशिष्टशकटे शकटविषये द्वयोः अपि गवोः किं समत्वं विद्यते तादृशशकटवहने समत्वं विद्यते समता विद्यते तद्वत् एकेन शब्देन जातिः व्यक्तिः इति उभयोः अपि समतया शब्दस्य शक्तिः विद्यते शब्दः शक्त्या प्रतिपादयति इति ज्ञेयम् अन्यथा पर्यायत्वं स्यात् तथा न पूर्वपक्षात् विरोधपरिहारः पूर्ववत् किम तत्र किमर्थं जातिः त्यक्ता किमर्थं व्यक्तिः त्यक्ता इति यदि प्रश्नाः भवेयुः तर्हि ततः पूर्वं ये वादाः कृताः तद्वत् इति तत् चिन्तयतु एकवारं चिन्तयित्वा पूर्वपक्षः कः विद्यते तस्य विरोधः कः तस्य परिहारः कः इति चिन्तयतु त्रिकम् इति जातिव्यक्तिलिङ्गानि इत्यर्थः जातिः व्यक्तिः लिङ्गम् इति त्रितयमपि प्रातिपदिकस्य अर्थः वाच्याः सत्वरजस्तमो गुणानां साम्यावस्था नपुंसकत्वम् आधिक्यं पुंस्त्वम् अपचयस्त्रीत्वम् एतदपि पाठितं वा किञ्चित् लिङ्गं नाम किम् इत्युक्ते लिङ्गम् अत्र लोकविलक्षणं लोके तावत् लिङ्गम् अन्यथा विद्यते यदि एतादृशचिह्नानि भवेयुः एतादृश अवयवाः भवेयुः अवयवसन्निवेशः यदि एवं स्यात् तर्हि पुमान् यदि अन्यथा एवम् अवयवसन्निवेशः तर्हि स्त्री उभयोर्मध्ये यः भेदः विद्यते तादृशभेद अभावे तावत् नपुंसकः इत्येवं व्यवहारः कुत्र अस्ति एतादृशलिङ्गत्रयम् इत्युक्ते अर्थविषये पुरुषेषु अथवा पदार्थेषु पुरुषेषु एव मनुष्येषु एव एतादृश लिङ्गभेदाः सन्ति शब्दे मनुष्यवाचके तावत् तादृशलिङ्गानि न सन्ति एकः विषयः परन्तु वयं किं वदामः पश्यतु रामः पुमान् भवतु रामशब्दः किमर्थं पुमान् लक्ष्मीः स्त्री भवतु परन्तु लक्ष्मीशब्दः पुल्लिङ्गः इति किमर्थम् अङ्गीक्रियते इति अस्माकम् एकः प्रश्नः तस्य प्रश्नस्य किम् उत्तरम् इत्युक्ते तथा न यथा वा अर्थे लिङ्गस्य स्वीकारः तथा शब्देपि लिङ्गस्य स्वीकारः संस्कृतभाषायां विद्यते इतरभाषासु विशिष्य आङ्ग्लभाषायां तथा नास्ति किल तथा नास्ति एवञ्च एवञ्च शब्देपि लिङ्गम् अस्ति इति अङ्गीकर्तव्यं यथा वा अर्थे विद्यते तद्वत् तत्प्रतिपादके अर्थे यथा वा लिङ्गं विद्यते तद्वत् तत्प्रतिपादके लिङ्गे शब्देपि लिङ्गम् अस्ति एकः विषयः अन्यः विषयः भवतु शब्दे लिङ्गम् अस्तु नाम परन्तु अर्थे यथा लिङ्गं विद्यते तथैव शब्देपि लिङ्गं स्यात् इति किं स्वीकुर्मः स्वीकर्तुं शक्यते वा इति चेत् अर्धं स्वीक्रियते सः वदति ननु भोः अर्थे विद्यमानं लिङ्गम् अन्यत् शब्दे विद्यमानं लिङ्गम् अन्यत् एवं चिन्तयतु कुत्रचित् शब्दे विद्यमानं लिङ्गम् अर्थानुरोधेन भवेत् कुत्रचित् शब्दे विद्यमानं लिङ्गम् अर्थे विद्यमानं लिङ्गम् अननुसृत्य तद्विरुद्धतयापि भवितुम् अर्हति एवं संस्कृतभाषायां विद्यते इति कारणादेव अहं वदामि अर्थे विद्यमानं लिङ्गम् अन्यत् भवतु शब्दे विद्यमानं लिङ्गम् अन्यत् अर्थे विद्यमानं लिङ्गं किं रूपम् इत्युक्ते स्तनकेशवती स्त्री स्यात् लोमशः पुरुषः स्मृतः उभयोरन्तरं यच्च तदभावे नपुंसकम् इति एतादृशं लिङ्गम् अर्थे विद्यमानं लिङ्गम् अवगतं वा एतादृशं विद्यते एतच्च लौकिकं लिङ्गम् इति अस्य व्यवहारः समाप्तं तदनन्तरं ननु भोः अर्थेपि इदानीं पश्यतु इतरभाषापेक्षया संस्कृतभाषायाः कश्चन क्लेशः विद्यते किं कारणम् इत्युक्ते सर्वासु अपि भाषासु अर्थे यथा वा लिङ्गं विद्यते तदनुसृत्य एव शब्देपि लिङ्गं विद्यते यदि निर्दिश्यमाने पुंस्त्वं स्यात् तर्हि हि इति निर्दिश्यते आङ्ग्लभाषायां
यदि निर्दिश्यमाने स्त्रीत्वं स्यात् तर्हि शी इति प्रयुज्यते, तर्हि तदनुरोधेन शब्दः प्रयुज्यते। परन्तु केचन पदार्थाः सन्ति यत्र एतादृशं लिङ्गमेव नास्ति। लौकिकं लिङ्गम् इति स्तनकेशवती स्त्री स्यात् इति उक्तं किल, एताविधं एतावत् एतादृशं लौकिकलिङ्गं तावत् कुत्रचित् न। कुत्र मनुष्यभिन्न अथवा प्राणिभिन्नपदार्थेषु ये प्राणिनः सन्ति तद्भिन्नपदार्थेषु खट्वादिषु पुस्तकादिषु तादृशलिङ्गं नानुभूयते, लिङ्गं नास्त्येव किल। तर्हि किं वक्तव्यम् इति तत् किं करणीयम् इति तत्र प्रश्नः। तदर्थं किं वदति, अत्र किञ्चित् स्वीकुर्मः। सिद्धान्तमहं वदामि। शब्दः विद्यते किल, शब्दे यत् लिङ्गं विद्यते तत् लिङ्गं कुत्रचित् अर्थे विद्यमानलिङ्गानुरोधेन लौकिकलिङ्गानुरोधेन भवति इति उक्तम्। एवञ्च अर्धांशः समाप्तः। तद्भिन्नशब्दाः किल, तेषां शब्दानां विषये लिङ्गं लौकिकलिङ्गानुरोधेन न भवति। लौकिकलिङ्गं तावत् तत्र नैव सम्भवति। कुत्र जडादिपदार्थेषु अथवा प्राणिभिन्नपदार्थेषु न सम्भवति। तर्हि तद्भिन्नपदार्थवाचकेषु लिङ्गस्य सम्भवः कथम् इत्युक्ते तदर्थमेव लिङ्गानुशासनम् आरब्धम्। लिङ्गानुशासने एते शब्दाः एतल्लिङ्गाः एव इति तत्र नियमः कल्पितः। प्रयोगम् अनुसृत्य सः नियमः पठितः। एवं च गतिः स्त्रीलिङ्गे एव, गमनं पुल्लिङ्गः एव, गमनं नपुंसकलिङ्गमेव, गमः गमागमस्थं गमः आगमः इति वदामः। सर्वत्र गमः गमनं गतिः इति अर्थः समानः। परन्तु एतस्मात् हेतोः अयं शब्दः पुमाम्, अयं शब्दः स्त्री, अयं शब्दः नपुंसकः इत्येवं नियमः कृतः। एवं च तदनुरोधेन तत्र तस्मिन् अर्थे तत्तत् लिङ्गं त्वया अङ्गीकर्तव्यम्। तदनुरोधेन पुस्तकम् इति अस्ति वा, तर्हि पुस्तकशब्देन यदा अयं पदार्थः निर्दिश्यते तर्हि अत्र स्त्रीत्वं विद्यते। पदार्थे किं पुस्तकं नाम नपुंसकत्वं विद्यते। पदार्थे ग्रन्थः इति यदा ग्रन्थशब्देन एनं पदार्थं निर्दिशामः तर्हि अस्मिन् पदार्थे किं विद्यते, पुंस्त्वं विद्यते। पुस्तिका इति यदा वदामः तदानीम् अस्मिन्नेव पुस्तके नपुंसकत्वं विद्यते। एतच्च लोकविलक्षणं लिङ्गं। भवतु एतादृशं लिङ्गं किं रूपं? लिङ्गं पुंस्त्वं त्रिविधं लिङ्गम् इति उक्तं, तर्हि त्रिविधस्यापि लिङ्गस्य भिन्नभिन्नलक्षणं वक्तव्यं किल। तर्हि कीदृशं एतल्लिङ्गं किं रूपं भवति इति प्रश्ने सः वदति, सर्वोऽपि पदार्थः प्रकृतितत्त्वादेव जातः किल। प्रकृतिः इति प्रकृतौ तावत् त्रयः गुणाः सन्ति, सत्वरजस्तमो गुणाः। तर्हि सर्वेपि पदार्थाः गुणत्रयमयाः एव। तर्हि सत्वरजस्तमसां गुणानाम् आधिक्यं पुंस्त्वं, सत्वरजस्तमसां न्यूनता तावत् स्त्रीत्वं, समत्वं नपुंसकत्वम् इत्येवम् अत्र स्वीकर्तव्यं। तर्हि परन्तु अस्मिन् एकः एव पदार्थः, अस्मिन् पदार्थे सत्वरजस्तमांसि तावत् अधिकानि सन्ति, कदाचित् सत्वरजस्तमांसि तावत् न्यूनानि, कदाचित् समानि इति कथं वा मया ज्ञातुं शक्यते इति चेत् सः वदति, न यदा शब्दानुशासनानुरोधेन पुंस्त्वम् आश्रित्य ग्रन्थः इति शब्देन अयं निर्दिश्यते, तर्हि अत्र सत्वरजस्तमसां किम् आधिक्यम् अङ्गीकर्तव्यं। सत्वरजस्तमसाम् आधिक्यरूपं पुंस्त्वम् अत्र ग्रन्थः आनीयताम् इत्युक्ते पुंस्त्वविशिष्टग्रन्थः आनीयताम् इत्यर्थः। तच्च पुंस्त्वं किं रूपं, सत्वरजस्तमसाम् आधिक्यरूपम्
पुष्टिका आनीयताम् इत्युक्ते स्त्रीत्वम् इत्येवं तत्र निर्णयः। एवञ्च लोकविलक्षणं किञ्चित् लिङ्गं शब्दानुरोधेन प्रथमं तावत् अर्थे विद्यमानलिङ्गानुरोधेन शब्दे लिङ्गं स्वीकृतम्। इदानीं तावत् शब्दे विद्यमानलिङ्गानुरोधेन अर्थे लिङ्गं स्वीकृतं। तच्च लिङ्गं शास्त्रीयं लिङ्गम्। अवगतं वा? भवतु। इदानीं शास्त्रीयं लिङ्गं कस्मिन् पदार्थे अङ्गीक्रियते इत्युक्ते लौकिकलिङ्गं यत्र न सम्भवति तत्र एव शास्त्रीयं लिङ्गम् अङ्गीकृतं। लौकिकलिङ्गं यत्र न दृष्टं, त्रिविधमपि लिङ्गं, त्रिविधेषु अन्यतमम् अपि लिङ्गं यत्र न दृष्टं तत्र कुत्र इत्युक्ते पुस्तकादिषु अङ्गीकृतम्। एवमेव किल इत्युक्ते न शब्दः अत्र प्रधानः। यदि कस्मिंश्चित् प्राणिनि पुंस्त्वं विद्यते परन्तु तस्य वाचकः शब्दः नपुंसकलिङ्गः इति शास्त्रेण निर्दिष्टः स्यात् तर्हि तदनुरोधेन तत्र नपुंसकत्वमेव अङ्गीकर्तव्यं पदार्थे। न हि दृष्टे अनुपपन्नं नाम इति कथा अत्र न प्रसरति। कुत्र पुरुषः कश्चन विद्यते, सः मम सखा अस्ति, तत्र पुंस्त्वमस्ति, लोमशः पुरुषस्मृतः इति तत्र लोमविशिष्टः सः, पुंस्त्वं सम्यक् विद्यते तत्र, परन्तु मित्रम् इति तमहं निर्दिशामि। तर्हि मित्रशब्दः नपुंसकलिङ्गः एव इति शास्त्रं वदति। तर्हि शब्दानुरोधेन तत्र नपुंसकत्वं स्यात्। लौकिकरीत्या यदि पश्यामः तर्हि दृष्टं पुंस्त्वं तत्र विद्यते, उभयोः विरोधः। तर्हि अर्थान् न हि दृष्ट्या अनुपपन्नं नाम इत्युक्त्वा अर्थानुरोधेन मित्रः इति प्रयोक्तुं शक्यते? नैव शक्यते किल। किं कर्तव्यम् इत्युक्ते तत्र शब्दप्रमाणेन सत्वरजस्तमसां समत्वरूपं नपुंसकत्वं तत्र विद्यते इति अङ्गीकर्तव्यम्। इत्युक्ते लौकिकं पुंस्त्वं तत्र नास्ति इति अहं न वदामि। मित्रशब्देन तत्र तस्य निर्देशात्, मित्रम् इति मित्रशब्देन तस्य निर्देशात् लोमशः पुरुषस्मृतः इत्येवं रूपं पुंस्त्वं तत्र नास्ति इति न वदामि, अपि तु सत्वरजस्तमसां साम्यावस्था विद्यते इति वदामि, तावदेव। एवं च सत्वरजस्तमसां साम्यावस्थारूपम् एकं लिङ्गं, स्तनकेशवती स्त्री स्यात् इति एकं लिङ्गं, तत्र द्विविधमपि लिङ्गं विद्यते। तस्मिन् लौकिकं लिङ्गं विद्यते लोमशः पुरुषस्मृतः इत्येतत् लिङ्गं, शास्त्रीयं लिङ्गं विद्यते सत्वरजस्तमसाम् उभयोः विरोधः नास्ति किल। विद्यते वा? विद्यते नास्ति। किं कारणम् इत्युक्ते लिङ्गलक्षणमेव भिन्नं। कदा एवञ्च एकस्मिन्नेव पदार्थे पुंस्त्वमपि विद्यते नपुंसकत्वमपि विद्यते। इदानीं प्रश्नः न कर्तव्यः कीदृशः, कथं भोः विरुद्धयोः लिङ्गयोः युगपत् एकस्मिन् पदार्थे कथं सम्भवः इत्युक्ते सम्भवति। किं कारणं? यद्यपि नो लौकिकमेव लिङ्गं, लौकिकमेव कस्य पुंस्त्वस्य किं नपुंसकत्वं बाधकम् इत्युक्ते लौकिकपुंस्त्वस्य लौकिकनपुंसकत्वमेव बाधकं भवति, परन्तु लौकिकपुंस्त्वस्य शास्त्रीयनपुंसकत्वं बाधकं न भवति। एवं च शास्त्रीयं लिङ्गमादाय भवतु एकस्मिन् पदार्थे बहवः धर्माः सन्ति, परन्तु यं कमपि धर्मम् आश्रित्य यः कोऽपि शब्दः प्रवृत्तुम् अर्हति किल। अयं पदार्थः विद्यते, अत्र पुस्तकत्वमपि विद्यते, पदार्थत्वमपि विद्यते, द्रव्यत्वमपि विद्यते, रक्तत्वमपि विद्यते। एवं च रक्तत्वमाश्रित्य रक्तः इति वक्तुं शक्नोमि। रक्तः इति उक्तत्वात् पुस्तकत्वं नास्ति इत्यर्थः वा? अवगतं वा? एवं रीत्या तत्र विद्यमान लौकिक नपुंसकत्वमादाय मित्रं, तत्र विद्यमान लौकिक न शास्त्रीय, तत्र विद्यमान शास्त्रीय नपुंसकत्वमादाय मित्रमिति प्रयुक्तं। तत्रैव यत्
पुंस्त्वं विद्यते तद् आधारीकृत्य सखा इत्यपि प्रयोक्तुं शक्यते। कदाचित् तावत् इदानीं सखा इति ब्रवीमि, इदानीं पश्यतु, सखा इति प्रयोगकाले तत्र इत्युक्ते तस्मिन् पुरुषे किं लोमशः पुरुषस्मृतः इति तादृशलौकिकं पुंस्त्वं विद्यते वा? भवतु। सखा शब्दः पुल्लिङ्गः वा न वा? पुल्लिङ्गः। तर्हि शब्देपि पुंस्त्वं विद्यते, शब्देपि। तर्हि शब्दः स्त्रीलिङ्गः इति प्रमाणमस्ति वा? नास्ति। तर्हि अत्र किं स्वीकर्तव्यं? लौकिकमपि पुंस्त्वं विद्यते, शास्त्रीयमपि पुंस्त्वं विद्यते इति उभयमपि पुंस्त्वं स्वीक्रियताम्। लौकिकलिङ्गसत्त्वे तावत् प्रत्यक्षं प्रमाणं, शास्त्रीयलिङ्गसत्त्वे तावत् सखा इति शब्दनिष्ठलिङ्गं प्रमाणं। सखा शब्दः, सखी शब्दः नपुंसकलिङ्गः इति शास्त्रं नास्ति, अतः सखी शब्दः पुल्लिङ्गः। अतः तत्र शब्देपि लिङ्गम् अस्माभिः स्वीकृतं। पश्यतु, शब्दः विद्यते, यथा वा अर्थे लिङ्गं तद्वत् सखी शब्दे विद्यमानं लिङ्गं कीदृशम् इत्युक्ते शब्दे विद्यमानं लिङ्गं सत्वरजस्तमसाम् आधिक्यरूपं लिङ्गं, तद्वाच्येपि तत् लिङ्गमस्ति। तत्र लौकिकं लिङ्गम्, उभयोः अपि लौकिक अर्थे लौकिकलिङ्गस्य शास्त्रीयलिङ्गस्य इति उभयोः समन्वयः भवति, उभयोः अपि आश्रयणं भवति। एवं रीत्या शब्दानां विषये अस्माभिः लिङ्गं स्वीक्रियते। इदानीं लिङ्गविषयकमानो ஒரு कथा இது जातिव्यक्तिलिङ्गानि इत्यर्थः। सत्वरजस्तमसो सत्वरजस्तमांसि शब्देपि विद्यते किल। सत्वरजस्तमो तमो गुणाः सन्ति किल, तेभ्यः एव गुणेभ्यः सर्वेषामपि सृष्टिप्रक्रिया। अतः शब्दः अन्तिमः विद्यते। शब्दः नाम तन्मात्रा, पञ्चतन्मात्रासु शब्दः अपि अन्यतमः। प्रकृतेः सकाशात् गुणाः उद्भवन्ति। गुणाः इत्युक्ते त्रयः गुणाः। तत्र किं भवति, अहङ्कारतत्त्वं ततः जायते। तदनन्तरं तस्मात् तत्र अहङ्कारं तातु तत्र अहङ्कारत्रयं, सात्विक अहङ्कारः, तामसाहङ्कारः, राजसाहङ्कारः इति तत्र त्रिविध अहङ्काराः स्वीक्रियन्ते। तत्र सात्विक अहङ्काराः सन्ति। सात्विक अहङ्कारेभ्यः कर्मे ज्ञानेन्द्रियाणाम् उत्पत्तिः। राजसाहङ्कारात् कर्मेन्द्रियाणाम् उत्पत्तिः। तामसाहङ्कारात् तदुक्तं किल, सात्विक अहङ्कारात् ज्ञानेन्द्रियाणां, तद्वत् मनसः अपि उत्पत्तिः। तदनन्तरं राजसाहङ्कारात् तावत् कर्मेन्द्रियाणाम् उत्पत्तिः। तामसाहङ्कारात् पञ्चतन्मात्राणाम् उत्पत्तिः। तत्र आकाशात् तत्र किं शब्दात् आकाशस्य उत्पत्तिः, शब्दात् आकाशस्य उत्पत्तिः, स्पर्शात् वायोः उत्पत्तिः, रूपात् वह्नेः उत्पत्तिः, स्पर्शात् वायोः तदुक्तं वा, स्पर्शात् वायोः उत्पत्तिः, रसात् जलस्य उत्पत्तिः, शब्दात् आकाशस्य उत्पत्तिः, गन्धात् அது சொல்லியா நான் சரி, गन्धात् पृथिव्याः, शब्दात् आकाशः उत्पद्यते, स्पर्शात् वायुः उत्पद्यते, रूपात् वह्निः उत्पद्यते, रसात् जलम् उत्पद्यते, गन्धात् पृथिवी उत्पद्यते। तर्हि तत्र 10 सन्ति। तदनन्तरं कर्मेन्द्रियाणि 5 सन्ति, 15। तदनन्तरं ज्ञानेन्द्रियाणि इत्युक्ते तत्र तावत् 5, तद्वत् मनःषष्ठानीन्द्रियाणि इति 6 सन्ति, मिलित्वा 21। तदनन्तरं बुद्धिः उक्तं वा? अब முடிஞ்சிட்ட முதல்லயே என்னாச்சு திடீர்னு? श्रोत्र त्वक् चक्षुर्जिह्वा घ्राणाख्यानि मनश्च सात्विकाहङ्कारे। एवञ्च अहङ्कारः कस्मात् उत्पद्यते इत्युक्ते बुद्धेः उत्पद्यते। अदु नडुल उट्ट मोदल सोल्लुம்போது एवञ्च अत्र 21 अहङ्कारः तावत् अहङ्कारः
द्वाविंशः बुद्धिः तावत् त्रयोविंशः प्रकृतिः तावत् चतुर्विंशः चतुर्विंशति तत्त्वानि तत्र प्रकृति இப்போ வந்து வேதாந்தத்தை நடத்திட்டேன் இதுக்கு சிருஷ்டி பிரக்ரியை உங்களுக்குலாம் வருமா எதுவும் சத்வரஜஸ்தமசாம் தாவத் சமஷ்டி रूपता प्रकृतिः इत्युच्यते व्यष्टि रूपता एव किमिति उच्यते गुणः इति तावदेव तावानेव भेदः किमर्थम् एतद् उक्तम् इत्युक्ते अन्ते पृथिवी तत्त्वमिति अङ्गीकृतं किल तावत्पर्यन्तं त्रयः अपि गुणाः सन्ति इति तदर्थं तत्र शब्दोऽपि विद्यते एवञ्च तत्रापि किं स्यात् परन्तु तत्र भेदः भवेत् सत्वरजस्तमसां तावत् कस्यचित् एव गुणस्य तावत् आधिक्यं भवति सः अन्यः विषयः அது வேற விட்டுடலாம் நாம் அதை இருக்குன்னு சொல்கிறதுக்காக வந்தேன் நான் சப்தத்துலேயும் உண்டுன்னு சொல்கிறதுக்காக வந்தேன் சத்வரஜஸ்தமோ குணானாம் சாம்யாவஸ்தா நபும்சகத்வம் ஆதிக்யம் பும்ஸ்துவம் அபச்சயः ஸ்திரீத்வம் तत्तच्छब्दनिष्ठं तत्तच्छब्दवाच्यं च लिंगं कुत्र विद्यते तत्तच्छब्दनिष्ठं लिंगं तत्तच्छब्दवाच्यं च पश्यतु रामः इति शब्देपि पुंस्त्वं विद्यते रामशब्दवाच्यः यः विद्यते तत्रापि पुंस्त्वं विद्यते रामशब्दः रामशब्दवाच्ये विद्यमानं पुंस्त्वमपि प्रतिपादयति रामः इत्युक्ते पुंस्त्वविशिष्टः रामः इत्यर्थः अवगतं वा त्रयः प्रातिपदिकार्थाः इति पक्षे घटः इति शब्दः घटत्वं प्रतिपादयति घटव्यक्तिं प्रतिपादयति पुल्लिङ्गमपि प्रतिपादयति अतः त्रिकं प्रातिपदिकार्थः अतः फलम् अत एव घटशब्दवाच्यत्वेन यदा कम्बुग्रीवादिमत्पदार्थप्रतीतिः तदानीं पुंस्त्वविशिष्टत्वेन तस्य भानम् अस्माभिः यदा घटिका इति घटिका शब्देन कम्बुग्रीवादिमत्पदार्थस्य बोधनं तदानीं स्त्रीत्वविशिष्टत्वेन तस्य अर्थस्य बोधः यतः शब्दे लिङ्गं विद्यते यतः लिङ्गं शब्द न केवलं शब्दनिष्ठम् अपि तु शब्दवाच्यमपि तत्तत् शब्दवाच्यं च तमेव विरुद्धधर्ममादाय तटाति शब्दाः भिद्यन्ते तमेव विरुद्धधर्ममादाय एकः एव पदार्थः तत्र तटः इति रामविषये इतः पूर्वं विचारः कृतः रामविषयेन मित्रमिति मित्रं सखा इति तद्विषये विचारः इदानीं नदी समीपप्रदेशः विद्यते नद्याः समीपप्रदेशः विद्यते तत्र सः प्रदेशः तावत् न प्राणी एवञ्च तत्र स्तनकेशवती स्त्री स्यात् इति लौकिकं लिङ्गं नैव सम्भवति परन्तु यतः प्रकृतितत्त्वात् उत्पन्नः सः प्रदेशः अतः तत्र सत्वं रजः तमः इति त्रयमपि अवश्यं भवत्येव त्रयः गुणाः भवेयुरेव तत्र यतः सर्वोऽपि पुरुषः एकगुणविशिष्टत्वेन नास्ति किं सत्यं कदाचित् अहं सात्विकः भवामि कदाचित् राजसः कदाचित् तामसः भवामि प्राणिविषये न केवलं प्राणिविषये अप्राणिविषयेपि एवमेव तट समीपप्रदेशः नदी समीपप्रदेशः तावत् अप्राणि तत्र सत्वरजस्तमसाम् आधिक्यं कदाचित् स्यात् तस्य पुंस्त्वमिति नाम न्यूनता स्यात् सत्वरजस्तमसां स्त्रीत्वं साम्यावस्था स्यात् नपुंसकत्वम् एवं च नदी समीपप्रदेशे त्रीणि अपि लिङ्गानि भवेयुरेव तत्र स एव प्रदेशः तटः इति शब्देन यदा प्रयुज्यते तदानीं प्रयोक्ता तावत् तत्र विद्यमानं पुंस्त्वम् आधारीकृत्य प्रयुक्तवान् इति अस्माभिः ज्ञेयम् एवञ्च तटः इति प्रयुक्ते पुंस्त्वविशिष्टः जलसमीपप्रदेशः इति बोधः तमेव विरुद्धधर्मं वस्तुतः एतत् त्रिविधमपि लिङ्गं शास्त्रीयमेव इतः पूर्वं तावत् विरोधः नास्ति इति कदाचित् प्रतिपादितं
कस्य मित्रशब्दविषये सखिशब्दविषये च इदानीं वस्तुतः यतः तत्र एकं तावत् लौकिकं लिङ्गम् अन्यत् तावत् शास्त्रीयं लिङ्गं जलसमीप देशे तावत् शास्त्रीयमेव लिङ्गम् अतः एव तत्र विरुद्धं विद्यते परन्तु क्षणादिभेदात् प्रथमक्षणे तावत् तटः इति प्रयुक्तवान् द्वितीयक्षणे तटी इति प्रयुक्तवान् यतः द्वितीयक्षणे तत्र विद्यमानं स्त्रीत्वम् आधारीकृत्य प्रयोगः तृतीयक्षणे नपुंसकत्वम् आधारीकृत्य प्रयोगः इति सर्वोऽपि प्रयोगः विरुद्धधर्ममादाय प्रयोगाः किं सङ्गच्छन्ते एव तमेव विरुद्धधर्ममादाय तटादिशब्दाः भिद्यन्ते एवं च तटशब्दः अन्यः तटीशब्दः अन्यः तटमिति शब्दः अन्यः वाच्यः यद्यपि एकः तथापि तत्र धर्मः विद्यते किल तदवच्छेदकः तत्र तत्र भिन्नः इति कारणात् शब्दः भिन्नः भिन्न भिन्नः अतः शब्दोऽपि भिद्यते एकः शब्दः नास्ति तटशब्दः त्रिलिङ्गेषु अस्ति गौणप्रयोगः सत्यं सत्यं सत्यम् अणुपूर्वी एकमिति कृत्वा एवं तत्र सत्यं भूयसा अनुपूर्वी समाना वस्तुतः सर्वथा अनुपूर्वी समाना नास्ति तटी इत्यत्र ईकारः विद्यते तटः इत्यत्र ईकारः नास्ति सत्यं प्रयोगे तावत् प्रातिपदिकं नास्ति यतः केषाञ्चित् अनेकलिङ्गत्वव्यवहारस्तु समान अनुपूर्वीकत्वेन शब्दानाम् अभेद आरोपात् एतदेव अनेकलिङ्ग किं कश्चन शब्दः उच्यताम् सरः इति किमर्थं तथा उच्यते वस्तुतः अनेकलिङ्गः नास्ति तत्र पुल्लिङ्गः शब्दः अन्यः स्त्रीलिङ्गशब्दः अन्यः नपुंसकलिङ्गशब्दः अन्यः कथं वा परन्तु अनेकलिङ्गः कः सः शब्दः इति कथं प्रयुज्यते यदा तावत् ईषदपि भेदः नास्ति तदानीम् अनेकलिङ्गः इति वक्तुं शक्यते यदा तावत् ईषद्भेदः विद्यते तदानीं कथम् इति प्रश्नः केषाञ्चित् अनेकलिङ्गव्यवहारस्तु समान आनुपूर्वीकत्वेन आनुपूर्वी समाना विद्यते इति कारणात् अन्यदपि अस्तु अन्यद् भवतु समान आनुपूर्वविशिष्टः कश्चन शब्दः स्वीक्रियताम् यदा दकारान्तः त्रिलिङ्गः युष्मच्छब्दः सत्यं वा युष्मच्छब्दविषये कथं निर्देशः भवति युष्मद् अस्मद् शब्दविषये शब्दमञ्जर्यां कथं निर्देशः विद्यते ननु तत्र उपरि कीदृशनिर्देशः भवतु त्वम् अहम् इति सर्वेषु लिङ्गेषु भवति वा न वा तर्हि त्रिलिङ्गः शब्दः साधु वा न वा परन्तु असाधु इति अयं पृच्छति किं कारणम् इत्युक्ते यदा पुरतः दृश्यमानं पुरुषम् अभिलक्ष्य त्वम् इति प्रयुज्यते तर्हि पुरतः विद्यमाने पुरुषे लौकिकं पुंस्त्वमेव विद्यते न तु स्त्रीत्वं तर्हि तत्र विद्यमानं पुंस्त्वम् आधारीकृत्य यदि अयं शब्दः प्रयुज्यते तर्हि अयं शब्दः पुल्लिङ्गः एव न तु स्त्रीलिङ्गः यदा स्त्रीविषये प्रयुज्यते तदानीम् अयं स्त्रीलिङ्गः एव न तु पुल्लिङ्गः यदा नपुंसकलिङ्गविषये प्रयुज्यते तदानीम् अयं शब्दः नपुंसकलिङ्गः एव एवञ्च भिन्नभिन्नप्रकरणेषु भिन्नभिन्नलिङ्गः एव भिन्नभिन्नलिङ्गे एव अयं शब्दः स्यात् युगपत् तस्य त्रिलिङ्गत्वेन कथं व्यवहारः इति चेत् वस्तुतः एकः शब्दः युगपत् त्रिलिङ्गः न भवति तत्र पुंस्परः त्वं शब्दः अन्यः स्त्रीपरः त्वं शब्दः अन्यः वृक्षादिपरः त्वं शब्दः अन्यः अथवा शिलादिपरः त्वं शब्दः अन्यः एव अतः एकः एव शब्दः त्रिलिङ्गः कदापि न भवति तथापि त्रयाणामपि शब्दानाम् आनुपूर्वी समाना विद्यते इति कारणात् समानः शब्दः इति अस्माकं भ्रान्तः व्यवहारः वस्तुतः भिन्नः भिन्नः एव यतः वाच्ये भेदस्य विद्यमानत्वात् वाचकेपि भेदः वाच्ये प्रत्यक्षतया भेदः विद्यते
त्वम् इति यदा स्त्री निर्दिश्यते तदानीं प्रत्यक्षलौकिकलिङ्गम् अनुभूयते स्त्रीत्वरूपम् अतः तत् प्रतिपादकः शब्दः अपि भिन्नः एव अनुपूर्वी सर्वथा समाना भूयसा न सर्वथा समाना विद्यते एवञ्च समान आनुपूर्वीकत्वेन शब्दानाम् अभेद आरोपात् आनुपूर्वी समाना विद्यते इति कारणात् अस्माभिः अभेदः आरोपितः अवगतं वा अश्वादिविषये तत्र तावत् भूयसा एव किं विद्यते सादृश्यं विद्यते अत्र तावत् सर्वथा सादृश्यं विद्यते सर्वथा सादृश्ये सत्यपि भिन्नभिन्नः एव शब्दः तथापि अभेदः अस्माभिः उपचर्यते अभेदः आरोप्यते एवञ्च पदार्थपदे पुंस्त्वमेव सर्वे पदार्थाः इति जगति विद्यमानानां सर्वेषामपि अन्तर्भावः तत्र पदार्थशब्देन यदा सर्वे निर्दिश्यन्ते तदानीं पुंस्त्वविशिष्टाः जगति कोऽपि स्त्रीत्वविशिष्टः नास्ति व्यक्तिपदे स्त्रीत्वमेव न केवलं पदे पदार्थे अपि न केवलं पदार्थे अपि तु पदे अपि रेण्डुति वाङ्गिकं वा पदार्थे पुरुषे यदि स्त्रीशब्देन उच्यते चेत् व्यक्तिशब्देन उच्यते चेत् तत्र गुणादिकं स्वीकृत्य स्त्रीत्वं सत्यं वस्तुपदे नपुंसकत्वमेव इति सर्वत्रैव लोके विद्यमानानां सर्वेषामपि विषये अयं पदार्थः इयं व्यक्तिः पुरुषं निर्दिश्य इयं व्यक्तिः इति प्रयोगः साधुः स्त्रियं निर्दिश्य किम् अयं पदार्थः इति प्रयोगः साधुः आमामा इदं वस्तु इति व्यवहारः तटः तटी तटम् इति च उपपद्यते तटः तटी एतादृशव्यवहाराः उपपद्यन्ते तच्च लिङ्गम् अर्थपरिच्छेदकत्वेन अन्वेति कथं लिङ्गम् अन्वेति अर्थपरिच्छेदकत्वेन इत्युक्ते लिङ्गस्य प्रधानतया न भानं रामः इत्युक्ते रामनिष्ठं पुंस्त्वमिति बोधः भवति अथवा पुंस्त्वविशिष्टः रामः इति बोधः भवति किं भवति रामः इत्युक्ते रामनिष्ठं पुंस्त्वमिति बोधः भवति अथवा पुंस्त्वविशिष्टः रामः इति बोधः भवति वद तर्हि लिङ्गं कथम् अन्वेति परिच्छेदकत्वेन एव अन्वेति कः विषयः इत्युक्ते रामशब्दस्य त्रयः किं प्रातिपदिकार्थाः त्रयः सन्ति घटशब्दं स्वीकुर्मः घट इत्युक्ते घटप्रातिपदिकस्य घटत्वं घटव्यक्तिः पुंस्त्वम् इति त्रिषु अपि समानतया शक्तिः विद्यते कथं विद्यते तथापि लिङ्गं परिच्छेदकत्वेन एव अन्वेति न तु प्रधानतया अवगतं वा तच्च लिङ्गम् अर्थपरिच्छेदकत्वेन अन्वेति इति पश्वादिशब्दोक्तं पशुस्त्रियां नास्ति इति पशुना इत्यादि विधिः न छाग्यादीन अङ्गत्वेन प्रयोजयति इति विभावनीयम् अनन्तरं पश्यामः गुरुभ्यो नमः।